विचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसुरचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्त अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजस्तथैव सम्प्राप्य रूपमहिमाशनयानभूष सुप्तैरमेव निगमप्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तवहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिस्तावीर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनचुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यश्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। प्रभवतो जगदण्डमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि। मायाहि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायमान सत्त्वाविलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसत्मतया मनसु यः प्राणिनां प्रतिफलं स्पर्माभुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनामिनि जधाम्नि तले च तस्य देवी महेश हरिधाम सुतेषु तेषु ते प्रभावनि च या विहितश्च येन गोविन्दमादिपुरुषं